CIET NCERT द्वारा प्रस्तुतमस्ति सप्तम कक्षायाः संस्कृतध्वनि पाठ्यपुस्तकं दीपकम्। पञ्चमः पाठः पृष्ठसङ्ख्या 47। अत्र पृष्ठे दक्षिणभागे एकं QR कोड् अस्ति। QR कोड् मध्ये पाठसम्बद्धाम् अन्यां सन्दर्भसामग्रीं प्राप्नुमः। सेवा हि परमो धर्मः। अत्र पृष्ठे 3 चित्राणि सन्ति। प्रथमे चित्रे कक्षायाम् एका अध्यापिका छात्रान् सम्बोधयति। कक्षायां बहवः छात्राः सन्ति। एकः विशिष्टः दृष्टिहीनः छात्रः अपि उपविष्टः अस्ति। शिक्षिका पृच्छति, प्रियच्छात्राः, जीवने सफलतायै मानवः किं किम् अर्जयेत्? छात्राः वदन्ति, पदवीं, विद्याम्, उपाधिं, धनम्। द्वितीये चित्रे शिक्षिका पृच्छति, किम् एतदेव पर्याप्तम्? छात्राः वदन्ति, अन्यत् किम् आवश्यकं महोदये? तृतीये चित्रे शिक्षिका वदति, मानवीयाः गुणाः अपि आवश्यकाः भो। यथा सिद्धार्थस्य जीवने विद्या, धनं, पदं च सर्वमपि आसीत्, किन्तु मानवीयगुणैः एव सः महात्मा बुद्धः जातः। छात्रा पृच्छति, आर्ये के ते मानवीयाः गुणाः? पृष्ठसङ्ख्या 48। अत्र बहूनि चित्राणि सन्ति। प्रथमे चित्रे महात्मा बुद्धः वृक्षस्य अधोभागे ध्यानमग्नः अस्ति। द्वितीये चित्रे वने सिद्धार्थः तिष्ठः अस्ति। सः कुक्षौ मूर्छितं हंसं धारयति। सिद्धार्थः तस्य व्रणान् पश्यति, दुःखी च अस्ति। अपरत्र तस्य भ्राता हस्ते धनुः आदाय विस्मयेन सिद्धार्थं पश्यति। तृतीये चित्रे शिक्षिका वदति, सत्यं, करुणा, उदारता, सेवा, परोपकारः, अक्रोधः इत्यादयः मानवीयाः गुणाः सन्ति। अद्य एतैः गुणैः सम्बद्धाम् एकां कथां पठामः। स दृष्टिविहीनः छात्रः वदति, आम् मान्ये, वयमपि पठितुम् इच्छामः। पृष्ठसङ्ख्या 49। अत्र एकं चित्रमस्ति। चित्रे नागार्जुनः आत्मना भोजनं पचति। सः पाकशालायां पात्राणि आदाय आसन्दे उपविश्य धैर्येण पाकं करोति। कः नागार्जुनः अस्ति इति विषये ज्ञास्यामः। नागार्जुनः प्रसिद्धः रसायनशास्त्रज्ञः, चिकित्सकः च आसीत्। सः अहोरात्रं प्रयोगशालायां कार्यं करोति स्म। एकदा सः महाराजं निवेदितवान्, महाराज, मम चिकित्साकार्याय एकः सहायकः आवश्यकः इति। राजा एतद् अङ्गीकृतवान्, उक्तवान् च, अस्तु, अहं व्यवस्थां करोमि। श्वः केचन योग्याः युवकाः आगमिष्यन्ति। भवान् परीक्षां कृत्वा तेषु युवकेषु कमपि योग्यं स्वीकरोतु इति। अपरस्मिन् चित्रे युवकः नागार्जुनश्च परस्परं वार्तालापं कुरुतः। अन्यस्मिन् दिने द्वौ युवकौ आगतवन्तौ। नागार्जुनः द्वयोः विद्याभ्यासविषये पृष्टवान्। द्वयोः अपि विद्याभ्यासविषयः समानः एव आसीत्। तदा नागार्जुनः तौ एकं विशिष्टं रसायनं निर्माय आगच्छताम् इति सूचितवान्। तदर्थं दिनद्वयस्य अवसरं दत्तवान्। गमनसमये राजमार्गेण गच्छताम् इत्यपि सूचितवान्। दिनद्वयानन्तरं नागार्जुनस्य समीपे प्रथमः युवकः आगतवान्। औषधनिर्माणे किमपि कष्टं न अभवत् खलु इति नागार्जुनः पृष्टवान्। युवकः स्वनिष्ठां दर्शयितुं
स्वगृहस्य समस्याः वर्णितवान्। पितुः उदरवेदना, मातुः ज्वरः च आसीत्, तथापि अहं तत्सर्वं परित्यज्य औषधं निर्मितवान् इति उक्त्वा नागार्जुनाय रसायनं दत्तवान्। पृष्ठसङ्ख्या 50। अत्रेकं चित्रमस्ति। चित्रे राजमार्गे निक्षिप्यमाणः एकः युवकः खिन्नः अस्ति। नागार्जुनः तं हस्तेन उत्थापनस्य प्रयासं करोति। तदभ्यन्तरे द्वितीयः युवकः अपि आगतवान्। सः खिन्नः आसीत्। तमपि नागार्जुनः पृष्टवान्। तदा युवकः उक्तवान्, अहम् औषधं निर्मातुं न शक्तवान् इति। किमर्थं न शक्तवान् इति नागार्जुनः पृच्छति। युवकः उक्तवान्, राजमार्गे अहं कञ्चित् रोगिणं दृष्टवान्। तस्य परिस्थितिः शोचनीया आसीत्। अहं तं स्वगृहं नीतवान्। दिनद्वयं तस्य एव सेवायां निरतः आसम्। अद्य प्रातः सः स्वस्थः अभवत्। अहं ततः साक्षात् अत्र आगतवान्। रसायननिर्माणार्थं समयम् एव न प्राप्तवान् इति। अत्र एकं चित्रमस्ति। चित्रे एकः पण्डितः युवकस्य सेवां शुश्रूषां च करोति। सः युवकः पर्यङ्के शयनावस्थायाम् अस्ति। सः पण्डितः च तं युवकम् औषधिं पाययति। पृष्ठभागे औषधनिर्माणं पाकं च भवति। तदनन्तरं नागार्जुनः द्वितीयं युवकं सहायकत्वेन स्वीकृतवान्। राजा एतं वृत्तान्तं श्रुत्वा आश्चर्यं प्रकटितवान्। सः नागार्जुनं पृष्टवान्, प्रथमः युवकः औषधं कृत्वा आनीतवान्, द्वितीयः तथा न कृतवान्, तथापि भवान् किमर्थं द्वितीयं चितवान्? नागार्जुनः अवदत्, द्वितीयः अपि औषधनिर्माणे कुशलः अस्ति, किन्तु तेन समयः न प्राप्तः, यतः सः सेवायां निरतः आसीत्। तं रोगिणम् अहं पूर्वमेव मार्गे दृष्टवान्, अतः राजमार्गेण गन्तव्यम् इति अहं युवकद्वयं सूचितवान्। प्रथमः रोगिणं दृष्ट्वा अपि अग्रे गतवान्। सः यन्त्रवत् कार्यं करोति। तस्मिन् सेवायां भावना नास्ति। सेवाभावनां विना चिकित्सकः कथं भवेत्? अतः अहं द्वितीयस्य चयनं कृतवान् इति। पृष्ठसङ्ख्या 51। वयं शब्दार्थान् जानीमः। शब्दः अर्थः हिन्दी इंग्लिश मातृभाषया अर्थं लिखन्तु। उपाधिं नामचिह्नम् उपाधिको डिग्री पदवीं पदनाम पदवी डेजिग्नेशन अथवा पोजीशन मानवीयाः मानवे भवितव्याः मानवों में होने वाले ह्यूमन रसायन शास्त्रज्ञः यह औषध शास्त्रम जानाति रसायन शास्त्र का विशेषज्ञ केमिस्ट एंड ड्रगिस्ट चिकित्सकः भिषक वैद्य फिजिशियन प्रयोगशालायां अनुसंधान परीक्षण कक्षे प्रयोगशाला में रिपीट इन द लेबोरेटरी अंगीकृतवान स्वीकृतवान स्वीकार किया एक्सेप्टेड व्यवस्थां प्रबंधनम व्यवस्था को अरेंजमेंट अन्यस्मिन् दिने अपरस्मिन् दिवसे अगले दिन ऑन अनदर डे राजमार्गः मुख्यमार्गः राजमार्ग हाईवे खिन्नः दुःखितः दुखी सैड अहं शक्तवान समर्थः अभवम मैं कर सका आई कुड डू रोगिणम अस्वस्थम रोगी को फॉर सिक पर्सन शोचनीया दयनीया दुःखदायी मिजरेबल निरतः लीनः मग्न इनग्रॉस्ड वृत्तांतम घटनाम प्रसंग को एनेक्डोट
चित्वान्, चयनं कृत्वान्, चुना, सिलेक्टेड, यंत्रवत्, यंत्रम इव, यंत्र की भांति, लाइक अ मशीन, कषायम, क्वाथम, काढ़ा को, हर्बल डिकॉक्शन। पृष्ठ संख्या 52। अत्र इदम् अवधेयम्। एकं, रसायनम् इति शब्दः आयुर्वेदशास्त्रे औषधम् इत्यस्मिन् विषये प्रयुज्यते। 2, तव तु प्रत्ययस्य प्रयोगः भूतकालार्थे अपि भवति। पठधन तव तु पुल्लिङ्गे, पठितवान् एकवचनं, पठितवन्तः बहुवचनं। स्त्रीलिङ्गे पठितवती एकवचनं, पठितवत्यः बहुवचनम्। उदाहरणानि: सः पठितवान्, सा पठितवती, छात्रः पठितवान्, राधिका पठितवती, छात्राः पठितवन्तः, बालिकाः पठितवत्यः। त्वं पठितवान्, त्वं पठितवती, अहं पठितवान्, अहं पठितवती। वयम् अभ्यासं कुर्मः। प्रश्न संख्या 1। अधोलिखितानां प्रश्नानाम् एकपदेन पदद्वयेन वा उत्तराणि लिखन्तु। कः प्रसिद्धः चिकित्सकः आसीत्? रिक्तस्थानं। ख, अन्यस्मिन् दिवसे कौ आगतौ? रिक्तस्थानं। ग, कः खिन्नः आसीत्? रिक्तस्थानं। घ, रुग्णस्य परिस्थितिः कथम् आसीत्? रिक्तस्थानं। ङ, नागार्जुनः सहायकरूपेण कं चित्वान्? रिक्तस्थानं। च, कां विना चिकित्सकः न भवति? रिक्तस्थानं। छ, नागार्जुनः युवकौ केन मार्गेण गन्तुं सूचितवान्? रिक्तस्थानं। रिक्तस्थानेषु उचितानि उत्तराणि लिखन्तु। प्रश्न संख्या 2। अधोलिखितानां प्रश्नानां पूर्णवाक्येन उत्तरं लिखन्तु। क, अहोरात्रं नागार्जुनः कुत्र कार्यं करोति स्म? ख, नागार्जुनः महाराजं किं निवेदितवान्? ग, प्रथमः युवकः कथं कार्यं कृतवान्? पृष्ठ संख्या 53। घ, द्वितीयः युवकः राजमार्गे रोगिणं दृष्ट्वा किं कृतवान्? ङ, सेवायाः भावना विना किं न भवेत्? आत्मना उत्तराणि लिखन्तु। प्रश्न संख्या 3। उदाहरणानुसारम् अधोलिखितानां पदानां स्त्रीलिङ्गरूपाणि लिखन्तु। एकवचनं, द्विवचनं। क, पठितवान्, पठितवती, पठितवत्यः इति उदाहरणं प्रदत्तम् अस्ति। अन्यानि आत्मना लिखन्तु। ख, गतवान्, रिक्तस्थानं, रिक्तस्थानं। ग, लिखितवान्, रिक्तस्थानं, रिक्तस्थानं। घ, खादितवान्, रिक्तस्थानं, रिक्तस्थानं। ङ, क्रीडितवान्, रिक्तस्थानं, रिक्तस्थानं। च, हसितवान्, रिक्तस्थानं, रिक्तस्थानं। छ, निवेदितवान्, रिक्तस्थानं, रिक्तस्थानं। ज, सूचितवान्, रिक्तस्थानं, रिक्तस्थानं। रिक्तस्थानेषु प्रत्ययं योजयित्वा उचितपदानि लिखन्तु। प्रश्न संख्या 4। उदाहरणानुसारम् अधोलिखितानां पदानां पुल्लिङ्गरूपाणि लिखन्तु। एकवचनं, बहुवचनं। क, पठितवती, पठितवान्, पठितवन्तः इति उदाहरणं प्रदत्तम् अस्ति। अन्यानि आत्मना लिखन्तु। ख, कृतवती, रिक्तस्थानं, रिक्तस्थानं। ग, दृष्टवती, रिक्तस्थानं, रिक्तस्थानं। घ, दत्तवती, रिक्तस्थानं, रिक्तस्थानं। ङ, प्रक्षालितवती, रिक्तस्थानं, रिक्तस्थानं। च, धावितवती, रिक्तस्थानं, रिक्तस्थानं। प्रश्न संख्या 5। उदाहरणानुसारं वाक्यानि परिवर्तयन्तु। यथा पिता कषायं पिबति। उदाहरणं प्रदत्तम् अस्ति। पिता कषायं पीतवान्। अन्यदपि उदाहरणम् अस्ति। अहं पुस्तकं नयामि। अहं पुस्तकं नीतवान् अथवा नीतवती। अन्यानि आत्मना लिखन्तु। क, युवकः आपणं गच्छति, रिक्तस्थानं। पृष्ठ संख्या 54। ख, सः रोटिकां खादति, रिक्तस्थानं।
ग महिलावस्त्रं ददाति रिक्तस्थानं घ बालकः द्विचक्रिकातः पतति रिक्तस्थानं ङ पितामही चलच्चित्रं पश्यति रिक्तस्थानं च अहं गृहपाठं लिखामि रिक्तस्थानं छ त्वं कुत्र गच्छसि रिक्तस्थानं ज अश्वाः वने धावन्ति रिक्तस्थानं झ बालिकाः शीघ्रम् आगच्छन्ति रिक्तस्थानं य वयं समुद्रतीरे पयोहिमं खादामः रिक्तस्थानं रिक्तस्थानेषु उचितानि उत्तराणि लिखन्तु। अत्र इदम् अवधेयम् वर्तमानकालक्रियापदेन सह स्म इति अव्ययस्य योजनेन भूतकालस्य अर्थः भवति यथा सः बाल्ये पुस्तकानि पठति। सः बाल्ये पुस्तकानि पठति स्म अर्थात् अपठत्। पठति स्म इत्यस्य अर्थः अस्ति अपठत्। प्रश्नसङ्ख्या 6 अनुच्छेदे कोष्ठकेषु केचन धातवः दत्ताः सन्ति। उपरि दत्तम् अवधेयांशं पठित्वा स्म इति अव्ययपदम् उपयुज्य अनुच्छेदं पुनः लिखन्तु। यथा शीर्षकं लिखन्तु। कृषकः प्रतिदिनं कृषिक्षेत्रं रिक्तस्थानं कोष्ठके गच्छ। जलसेचनं रिक्तस्थानं कोष्ठके क्री। कीटानां निवारणार्थं जैवौषधं रिक्तस्थानं कोष्ठके स्थापय। सः कृषिकार्यं सम्यक् रिक्तस्थानं कोष्ठके ज्ञा। अतः अन्ये कृषकाः संशयेन रिक्तस्थानं पृच्छ इति कोष्ठके। सः स्वाभिमानेन रिक्तस्थानं कोष्ठके जीव। अतः अहं कृषकः भूमिपुत्रः इति साभिमानं रिक्तस्थानं कोष्ठके वद। सः क्षेत्रे गोमयं रिक्तस्थानं कोष्ठके योजय न तु कृतकान् पदार्थान्। अतः व्रीहेः गुणवत्ता अधिका रिक्तस्थानं कोष्ठके भव। जनाः जालपुटमाध्यमेन तस्य तण्डुलं रिक्तस्थानं क्रीण। एवं तस्य परिवारस्य सर्वे जनाः कृषिकार्येण ससुखं रिक्तस्थानं जीव इति कोष्ठके। सः सर्वान् रिक्तस्थानं कोष्ठके वद। कृषकः न दीनः न च दरिद्रः परं सर्वेषां पोषकः इति। अत्र रिक्तस्थानेषु धातुना सह स्म इति योजयित्वा पदानि लिखन्तु। पृष्ठसङ्ख्या 55 योग्यताविस्तरः। स्वास्थ्यरक्षणाय नियमाः। ब्राह्मे मुहूर्ते उत्तिष्ठेत स्वस्थो रक्षार्थमायुषः सर्वमेव परित्यज्य शरीरमनुपालयेत्। भोजनान्ते पिबेत् तक्रं वासरान्ते पिबेत् पयः निशान्ते च पिबेत् वारि त्रिभिः रोगो न जायते। भूतकालः गतकालं ज्ञापयति। एवञ्च धातुना सह तवतु इति प्रत्ययस्य योजनेन अपि भूतकालार्थकानि पदानि भवन्ति। यथा पठधन् तवतु पठितवान् इति पुल्लिङ्गं, पठितवती इति स्त्रीलिङ्गम्। वर्तमानकालक्रियापदेन सह स्म इति अव्ययपदस्य योजनेन अपि भूतकालार्थः भवति। यथा गच्छति स्म अर्थात् गतवान् अथवा गतवती। लिखति स्म अर्थात् लिखितवान् अथवा लिखितवती। धातुः लट्लकारः वर्तमानकाले, लङ्लकारः भूतकाले, तवतु प्रत्ययः पुल्लिङ्गे, तवतु प्रत्ययः स्त्रीलिङ्गे, स्म प्रयोगः भूतकाले इति तालिका अग्रे अस्ति। गम् गच्छति, अगच्छत्, गतवान्, गतवती, गच्छति स्म। लिख, लिखति, अलिखत्, लिखितवान्, लिखितवती, लिखति स्म। गा, गायति, अगायत्, गीतवान्, गीतवती,
गायति स्म। पा पिबति अपिबत्, पीतवान् पीतवती पिबति स्म। श्रु शृणोति अशृणोत्, श्रुतवान् श्रुतवती शृणोति स्म। दा ददाति अददात्, दत्तवान् दत्तवती ददाति स्म। ज्ञा जानाति अजानात्, ज्ञातवान् ज्ञातवती जानाति स्म। क्री करोति अकरोत्, कृतवान् कृतवती करोति स्म। दृश् पश्यति अपश्यत्, दृष्टवान् दृष्टवती पश्यति स्म। स्था तिष्ठति अतिष्ठत्, स्थितवान् स्थितवती तिष्ठति स्म। पृष्ठ संख्या 56। परियोजना कार्यम् 1। परहितार्थं सेवारतानां पृष्ठ संख्या 56। परियोजना कार्यम् 1। परहितार्थं सेवारतानां प्रेरकाणां महात्मनां जीवनसम्बद्धां कथां सङ्गृह्णन्तु। 2। अस्माकं समाजे कुटुम्बे वा सेवाकार्यं कुर्वतः जनद्वयस्य विवरणं लिखन्तु। 3। भवतां परिवेशे विद्यमानानां आयुर्वेदीयसस्यानां पदार्थानां च नामानि लिखन्तु। तेषां स्वास्थ्यरक्षणलाभान् लिखन्तु। यथा बिल्वं पाचनक्रियां वर्धते, लवङ्गं दन्तसमस्याः कासं च नाशयति। 4। अधः कानिचन चित्राणि वाक्यानि च सन्ति। चित्राणि पश्यतु, वाक्यानि पठन्तु। इदानीम् उचितं वाक्यं चित्रेण सह योजयन्तु। वाक्यानि। अत्र वामभागे कानिचन चित्राणि सन्ति, दक्षिणभागे च वाक्यानि सन्ति। तेषाम् उचितेन चित्रेण सह मेलनं कुर्वन्तु। प्रथमे चित्रे माता पुत्रेण सह पात्राणि प्रक्षालयति। अपरत्र चित्रे केचन बालकाः चित्रणकार्यं कुर्वन्ति। अपरत्र चित्रे पितरौ स्तः एकः बालकः तौ जलं पाययति। अपरत्र चित्रे एका बालिका अस्ति, एका च धेनुः अस्ति। सा बालिका धेनु रोटिकां खादयति। अपरत्र चित्रे एकः पिता अस्ति, सः पर्यङ्के शयनावस्थायाम् अस्ति। सः पीडितः दुःखितः अथवा अस्ति। तस्य दक्षिणभागे एकः लघुबालकः अस्ति। अपरत्र वामभागे च बालिका अस्ति। बालिकायाः हस्ते औषधि अस्ति। वाक्यानि सन्ति। धेनुर्माता परमशिवा, नित्यं माता पित्रोः सेवा, रोगातुराणाम् उपचारः, गृहकार्येषु भगिन्याः साहाय्यं, परस्परं कार्यकरणे साहाय्यम् इति 5मः पाठः समाप्तः। सद्यः भवन्तः शृण्वन्तः 7मी कक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकं, ध्वन्याङ्कनं वीरेन्द्र रावत, वाचनस्वरः डॉ चंचल झा, निर्माणसहयोगिनः कुसुमलता, निर्देशनं निर्माणं च विमलेश चौधरी, प्रस्तुतिः च CIET NCERT नवदेहली, भारतम्।